अथ शीतला स्तोत्रम अस्यो श्री शीतला स्तोत्रस्य महादेव ऋषि अनुष्टुप छंदः शीतला देवता लक्ष्मीर्बीजं भवानी शक्तिः सर्वविस्फोटक निवृत्तये जपे पाठे विनियोगः ईश्वर उवाच वन्देऽहम् शीतलाम् देवीम् रासभस्ताम् दिगम्बराम् मार्जनीकलशोपेताम् शूरपालङ्कृतमस्तकाम् वन्देऽहं शीतलाम् देवीं सर्वरोगभयापहाम् यामासाद्यनिवर्तेत विस्फोटकभयम् महत् शीतले शीतले चेति यो भूयाद्दाः पीडितः विस्फोटकभयम् घोरम् क्षिप्रम् तस्य प्रणश्यति यस्त्वाम् उदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयम् घोरम् गृहे तस्य न जायते शीतले ज्वलदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंसस् त्वामाहुरजीवनौषधम् शीतले तनुनान् रोगान् नृणां हरसि दुस्त्ययान् विस्फोटकविजीर्णानाम् त्वमेकामृतवर्षिणी गलगण्डग्रहारोगा ये चान्येदारुणामृणां त्वदनुध्यानमात्रेण शीतले यान्ति संशयम् न मन्त्रो नौ तस्य पापरोगस्य विद्यते त्वामेका शीतले धात्रीम् पश्यामि देवताम् मृणालतं तु सदृशीम् ना हिन्मध्यसस्थिताम् यस्त्वाम् सञ्चित्यते देवि तस्य जायते अष्टकं शीतला देव्या यो नर प्रपठेत सदा विस्फोटक भय घोर गृहत न जायते श्रोतव्यं पठित श्रद्धा भक्ति सन्वित उपसर्ग विनाशायो परम स्वस्थयनम महत् शीतले तम जगन माता शीतले तम जगद पिता शीतले जगद्धात्री Si namo namo